श्री सूक्तम। हरि ओम। हिरण्यवर्णां हरिणीं सुवर्ण रजत सृजामं चंद्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मीं मणपगामिनीं यस्यां हिरण्यविन्देयं गामश्वं पुरुषाणहं अश्वपुरवां रथमद्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहुये शिर्मादेवी जुषतां कांसोस्मिता हिरण्यप्राकारां आद्रां ज्वलन्तीं तुप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहुये श्रियं चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टमलारां तां पद्मणिं शरण्यमहं प्रपद्ये अलक्ष्मीमेनश्यतां त्वां ऋणे आदित्यवर्णे तपसोदि जातु वनस्पतिस्थवरुक्षत्वबिल्वः तस्य फलानि तपसाणुदन्तु मायान्तरायाच्च बाह्यलक्ष्मीः उपेतु मा देव सखा कीर्तिश्च मणिना सह प्रादुर्भूतो सुष्मीराष्टेस्मिन् कीर्तिं रुद्धिं ददातु मे शुक्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं संवृद्धिं च सर्वानिर्णुद मे गृहात् गंधद्वारा दुराधर्षां नित्यपुष्टां करिषिणीं ईश्वरीं सर्वभूतानां तामिहोपहुये श्रियं मनसः काममाकुतिं वाचः सत्यं श्रीमहि पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि संभव कर्दमं श्रियं वासय मे कुले मातरं पद्ममालिनीं आपः स्रजन्तु स्निग्नादि चिक्लितवसमे गृहे नीच देवी मातरं श्रियं वासय मे कुले आद्राय करणीयष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह आद्रां पुष्करणीं पुष्टिं पिंगलां पद्ममालिनीं चंद्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मी मणपगामिनीं यस्यां हिरण्यप्रभुतं गावो दास्य श्वान विन्देयं पुरुषाणहं यः शुचिता प्रयतो भूत्वा जुहुयादाज्यमन्वहं सुक्तमं पञ्चदशमं च श्रीकामः सततं जपेत। पद्मानने पद्मौरु पद्माक्षी पद्मसंभवे तन्मे भजसि पद्माक्षी येन सौख्यमलभाम्यहम् अश्वदाये गोदाये धनदाये महादने धनं मे लभतां देवी सर्वकामाश्वं देहि मे पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलयाताक्षी विश्वप्रिये विश्वमनोनुकूले त्वत्पादपद्ममयि सनिध्वस्तं पुत्रं पौत्रं धनं धान्यं हस्तश्वादी गवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनम अग्निरं धनम वायुरं धनम सूर्यो धनम वसुः धनम इंद्रो बृहस्पतिर वरुणं धनम अस्तु मे वैनतेयं सोमं पिबहु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्य न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्त जपेत। सरसदनलये सरोजहस्ते धवलतरांशुकगन्ध्यमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यमः विष्णुपत्नीं क्षमादेवी माधवी माधवप्रियां लक्ष्मीं प्रियं सखीं देवीं नमाम्यच्युतवल्लभां महालक्ष्मीश्च विद्महे विष्णुपत्नीश्च धीमहि तन्नो लक्ष्मी प्रचोदयात्। श्रीवर्चस्वम् आयुष्यम् आरोग्यम् विधातात् शोभमानम् महीयते धान्यम् धनम् पशुम् बहुपुत्रलाभम् शतसंवत्सरम् दीर्घमायुः इति श्रीसूक्तम्।